చెప్పు నాన్న, నీ ఇంట్రొడక్షన్ చెప్పు. అందరికీ జై గురుదత్త. నా పేరు యశిక. నేను 4th క్లాస్ లో చదువుతున్నాను. మా అమ్మ పేరు అరుణ, మా నాన్న పేరు రవికుమార్, మా టీచర్ పేరు ఎస్ లక్ష్మి మేడం. నేను ఇవాళ మాడ్యూల్ ని శ్లోకాలు చెప్పబోతున్నాను. ఓకే, చెప్పు. నియతం కురు కర్మత్వం. నియతం కురు కర్మత్వం కర్మజ్యాయోష కర్మణః శరీరయాత్ర పచతే న ప్రసిద్ధ్యేద కర్మణః న కర్మణా మనారంభాత్ నైష్కర్మ్యం పురుష. మళ్ళా చెప్పు. నియతం కురు కర్మత్వం. నియతం కురు కర్మత్వం కర్మజ్యాయో హి కర్మణః శరీరయాత్రాపిచతే ప్రసిద్ధ్యేద కర్మణః యజ్ఞార్థాత్ కర్మణో యత్ర లోకోऽयं కర్మబంధనः తదర్థం కర్మ కౌంతేయ ముక్త సంవత్సమాచర సహ యజ్ఞాః ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతిः అనేన ప్రసవిష్యధ్వం ఏషవోత్తిష్ట కామధుక్ దేవాన్ భావయతానేన ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। తస్మాదసక్తః సతతం. तस्मादसक्तः सततं कार्यं कर्म करोति यः కార్యం కర్మ సమాచర. कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि శ్రేయాన్ స్వధర్మో విగుణః. श्रेयान् स्वधर्मो विगुणः परद्धर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परद्धर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेनाव्रियते वह्निः यथादर्शो मरेण च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च ఏవం పరంపరా ప్రాప్తం. एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मया तेजा योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया ఏ యథా మాం ప్రపద్యంతే. ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं గత సంగస్య ముక్తస్య. गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः प्रज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्मज्ञो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति శ్రద్ధావాన్ లభతే జ్ఞానం. श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अग्नश्च शुद्धधानश्च
संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः यत् योग योग योगसन्न्यस्त योगसन्न्यस्तकर्माणां ज्ञानसञ्छिन्नसंशयम् आत्मवन्तर्न कर्माणि निबध्नन्ते धनञ्जय तस्मादज्ञानसम्भूतं हृस्तं ज्ञानासिनात्मनः चित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः योगयुक्तो विशुद्धात्मा योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु न कर्मस्वनुसज्जते इन्द्रियाणीन्द्रियार्थेषु इन्द्रियाणीन्द्रियार्थेषु वर्तन्त वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन परमपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये विद्याविनयसम्पन्ने विद्या विनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पण्डिताः समदर्शनः दर्शिनः इहैवतार्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक् शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योगी युञ्जीत सततम् योगी युञ्जीत सततम् आत्मानं स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं शैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्तः आसीत् तत्परम् युक्त आसीत युक्तः आसीत् मत्परः हाँ। इन्द्रियण्येवं सदात्मानं योगी नियतमानसः सुखे शान्तिं निर्वाणपरमां मत्संस्थमधिगच्छति न यतो यतो निश्चरति यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येतत् आत्मन्येव वशं नयेत् प्रशान्तात्मा विगत प्रशान्तमनसं हीनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतं कल्मषं युञ्जन्नेवं सदात्मानं योगी योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् आत्यन्तं सुखमश्नुते सर्वभूतस्थितं यो माम् सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्धमानोऽपि स योगी मयि वर्तते आत्मपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् ततस्ततो नियम तस्याः निग्रहं मन्ये वायोरिव सुदुष्करम् कच्चिन्नो भयविभ्रष्टः
कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेतुमर्हस्य शेषतः त्वदन्यः चेता न हि प्रपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पार्वदेहिकं यतते च ततो भूयः संसिद्धः कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते हि वशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नादतमानस्तो योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः अर्जुन उवाच ఆ? యోగినామపి సర్వేషాం మళ్ళీ చెప్పు. योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समयुक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। చాలా బాగా చెప్పావు, వెరీ గుడ్, థ్యాంక్ యూ మ్యామ్. ఎక్సలెంట్. సో ఇంక చెప్పేది ఏం లేదు, అక్కడక్కడ కొంచెం స్లిప్ అయ్యావు, పర్వాలేదు, 1-2 పాజెస్ రావడం నార్మలే. కొంచెం ప్రాక్టీస్ చేసుకో, సరిపోతుంది. ఓకే. ఓకే మ్యామ్. ప్రొనౌన్సియేషన్ సూపర్ ఉంది, చాలా బాగుంది. దీర్ఘాలు మహాప్రాణాలు అన్ని వింటుంటే కూడా బాగుంది హాయిగా. ఓకే, కీప్ ఇట్ అప్ నాన్న, ఆల్ ద వెరీ బెస్ట్. యా, బాయ్.